वटुर्वा गेही वा यदिरपि जटी वा तदितरो नरो वा यः कश्चिद् भवतु भव किं तेन भवति यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वहसि गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे जले वा वह्नौ वा वसतु वसतेः किं वद फलम् सदा यस्यैवान्तः करणमपि शम्भो तव पदे स्थितं चद्योगोऽसौ स च परमयोगी स च सुखी असारे संसारे निज भजन दूरे जडधिया भ्रमन्तं मामन्थं परमकृपया पातुमुचितं मदन्यः को दीनः तव कृपणरक्षाति निपुनः त्वदन्यः को वामी त्रिजगति शरण्यः पशुपते प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः उपेक्षानो चेत् किं न हरसि भवध्यानविमुखां दुराशा भूयिष्ठां विधिलिपिमशक्तो यदि भवान् शिरस्तद्वदिधात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्नं करनखमुखेनैव लुलितम् विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कं संरक्ष्यं स खलु भुवि दैन्यं लिखितवान् विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारस् स्वयमपि च दीनावनपरः फलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलं कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषां निलिम्बानां श्रेणिर्निजकनकमाणिक्यमकुटैः त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखाः कियद्वा दाक्षिण्यं तव शिवमदाशा च कियती कदा वा मद्रक्षां वहसि करुणापूरितदृशा दुराशा भूयिष्ठे दुरधिपगृहद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासं किं न व्यपनयसि कस्योपकृतये वदेयं प्रीतिश्चेत् तव शिवकृतार्थाः खलु वयं सदा मोहाटव्यां चरति युवतीनां कुचगिरौ नटत्याशाखास्वटति झटिति स्वैरमभितः कपालिन् भिक्षो मे हृदय
वागपि मत्यन्तचपलं दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो। रघुनन्दन रघुरघुनन्दन रघुवर सेवन रघुपति चायन शतयोजन शतशतयोजन